यन्त्यं सूर्यो वारिमृदां यथा विनिमयो यत्र त्रिसर्गो मृषा धाम्ना स्वेन सदा निरस्तकुहकं सत्यं परं धीमहि कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। सूत उवाच महीपतिस्त्वतसत्कर्मगर्ह्यं विचिन्तयन् आत्मकृतं सुदुर्मनाः अहो मया नीचम् अनार्यवत्कृतं निरागसि ब्रह्मणि गूढतेजसी ध्रुवं ततो मे कृतदेवहेलनात् दुरत्ययं व्यसनं नातिदीर्घात् तदस्तु कामम् अघनिष्कृताय मे यथा न कुर्यां पुनरेव मद्धा अद्यैव राज्यं बलं वृद्धकोशं प्रकोपितब्रह्मकुलानलो मे दहतु अभद्रस्य पुनर्न मे अभूत् पापीयसीधीः द्विजदेवतासु सचिन्तयन् इत्थम् अथ अशृणोत् यथा मुनेः सुतोक्तात् निष्कृतिं तक्षकाख्यात् न स साधुमेने न चिरेण तक्षकात् अलं प्रसक्तस्य विरक्तिकारणम्। अनन्तरं पुनः एवमुच्यते इदानीं किमुच्यते अद्यैव राज्यं बलमुत्थकोशम् इत्यादिकम् उक्तं तेन अनन्तरं सचिन्तयन् इत्थं मुनेः सुतेन उक्तात् दुरितात् तक्षकाख्यात् सर्पात् निष्कृतिं स्वपापप्रायश्चित्तरूपां मृतिं यथावत् अशृणोत् सचिन्तयन्नित्तम् अथा अशृणोत् यथा मुनेः सुतोक्तात् तक्षकाख्यात् निष्कृतिं यथा अर्थात् यथावत् अशृणोत् स साधुमेने न चिरेण तक्षकात् अलं प्रसक्तस्य विरक्तिकारणम्। ऋषिप्रेषित गौरनामक गौरमुख अथवा गौरः गौरमुख नामक शिष्यात् अशृणोत् इत्यर्थः। स परीक्षित अलम् अतिशयेन प्रसक्तस्य विषयेषु आसक्तस्य स्वस्य तक्षकात् मरणम् तक्षकात् अलम् प्रसक्तस्य परीक्षित अलम् अतिशयेन प्रसक्तस्य विषयेषु आसक्तस्य स्वस्य तक्षकात् मरणं विरक्तिकारणं यतः अतः तत्साधु मेने इत्यर्थः। त्रिविक्रमः वो त्रिविक्रमा आम् आम् अभूत् ज्ञातं वा सः इदानीं किं कृतवान् स चिन्तयन् आसीत् एवम् अनन्तरम् अथ अशृणोत् अथ ऋचिकमुनिः शमीकमुनिः एकं शिष्यं प्रेषयामास। तस्य शिष्यस्य नामधेयं किं गौरमुखः। एवञ्च गौरमुखाख्यब्राह्मणात् अशृणोत् शुश्राव श्रुतवान्। कः आचार्य अस्माकं किञ्चित् श्लोकभिन्नरूपेण दृश्यते तत्र सचिन्तयन् इत्थमथा शृणोत् यथा मुनेः सुतोक्तो निर्ऋति तक्षकाख्यः निकृतिं तक्षकाख्यात् ससाधुमेने न चिरेण तक्षकानलं प्रसक्तस्य विरक्तिकारणम्। तदेव उक्तं मयापि। प्रायः तदेव तदेव अचिन्तयन् एवं चिन्तयन् आसीत्। कः इत्थं चिन्तयन् सः परीक्षित् तक्षकाख्यात् मुनेः सुतोक्तात् मुनेः सुतेन प्रेरितात् निष्कृतिं तक्षकाख्यात् निष्कृतिं तत्र अन्वयः निष्कृतिं कृत अपराध परिहारम्। किम् अपराध परिहारं किं तत् परिहारः कः इति चेत् देहवियोग लक्षणम्
अर्थात मृतिम मरणाख्य निष्कृतिम मरणाख्य परिहारम देह वियोग अस्माकं क्षम्यतां निरृति निकृतिम तत्र शब्दः निरृति तन्न भवति आ, कदाचित् एवं स्यात् निष्कृतिम अथवा निष्कृति निकृतिम परन्तु अयं शब्दः न निर्वृतिम् असाधु इत्यस्य एवम् असाधु निर्वृतिः इति शब्दस्य सन्तोषः इत्यर्थः आनन्दः इत्यर्थः अत्र देस् आङ्ग्लभाषया देस् दट् मीन्स् देस् किमपि न लिखितं मरणं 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 निर्वृति अतः निष्कृतिम् निष्कृति अथवा निकृतिम् किमपि भवति निष्कृतिम् इत्यपि भवति निकृतिम् इत्यपि भवति निकृतिम् इत्यर्थः अतः निकृतिं कृत अपराधपरिहारम् इत्यर्थः अपराधपरिहारः कः मरणमेव मृतिः एव तक्षकाख्यः निकृतिः निकृतिः अयं देह वियोगलक्षणं यथावत् शृणोत् इत्यन्वयः एवम् आकर्ण्य किम् अकरोत् सः किम् अकार्षीत् किम् अकार्षीत् सः किम् अकरोत् सः आकर्ण्य सः परीक्षिते स च आकर्ण्य तक्षकात् अचिरेण मम मरणं भवति अचिरेण मरणं अचिरेण मरणम् आकर्ण्य राज्यादिषु अलं प्रसक्तस्य राज्यादिषु अलं प्रसक्तस्य मम अलं प्रसक्तस्य इत्यस्य अतिशयेन प्रसक्तस्य राजभोगादिषु अतिशयेन प्रसक्तस्य अलं प्रसक्तस्य अतिशयेन भोगादिषु अहम् एतावत्पर्यन्तं प्रसक्तः अभिरतः निरतः अहम् आसम् अतः तादृशस्य मम विरक्तिकारणम् अभूत् विरक्तेः एतत् अयं शापं दत्तवान् किल अतः एतत् शापं मम विरक्तिकारणम् अभूत् इति साधुमेने सः साधुमेने इत्यस्य तत् साधुमेने समीचीनमेव तेन कृतं यतः अहं धर्मकार्यं विहाय विशेषरूपेण राजभोगादिषु अहम् अत्यन्तम् आसक्तः आसम् इदानीम् अतः अचिरादेव तक्षकात् मरणम् अवाप्यते इति यः वृत्तान्तः यां वार्ताम् अहं श्रुतवान् तदाकर्ण्य अहम् अलं प्रसक्तस्य भोगेषु अत्यन्तं प्रसक्तः अहम् अत्यन्तम् आसक्तस्य मम विरक्तिकारणम् अभूत् झटित्येव वैराग्यं सम्पन्नम् अतः सः साधुमेने समीचीनं यद्यपि मम वैराग्यम् आवश्यकमासीत् परन्तु अहं पुनः वानप्रस्थाश्रमं प्रति नैव गतवान् पुत्राः सन्ति जन्मेजयः इत्यादयः पुत्राः सन्ति तेषु राज्यभारं निक्षिप्य मया वनं गन्तव्यमासीत् एतावत्पर्यन्तं न गतवान् अहं केवलं राजभोगेषु एव व्यापृतः अहम् अतः विरक्तिकारणम् अभूत् इति तत्साधुमेने एतत् सर्वं यदभूत् तत्साधु समीचीनम् इति मेने सः ज्ञातवान् समीचीनम् इति उक्तम् सचिन्तयन्नित्तमतः शृणोद्यथा मुनेः सुतोक्तान् निष्कृतिम् अथवा निकृतिं तक्षकाख्याते
ससाधुमेनेन शिरेण तक्षकात् अलं प्रदक्तस्य विरक्तिकारणं निष्कृतिम् इति मास्तु, निकृतिम् इत्येव समीचीनं। यतः तत्र छन्दोभङ्गः भवति, अतः निष्कृतिम् इति यदि उच्यते तर्हि निकारस्य गुरुत्वं भवति, तन्न समीचीनम्। अत्र निकृतिं तक्षकाख्यात् समीचीनम्। ससाधुमेनेन शिरेण तक्षकात् अलं प्रसक्तस्य विरक्तिकारणम् अथो विहाय इमम् अमुञ्च लोकं विमृश्यतौ हेयतया पुरस्तात् कृष्णाङ्गसेवाम् अभिमन्यमानः उपाविशत् प्रायम् अमर्थ्य नद्याम् इति वर्तते। अथो विहायेममुञ्च लोकम् विमृश्यतौ हेयतया पुरस्तात् कृष्णाङ्गसेवाम् अभिमन्यमानः उपाविशत् प्रायम् अमर्त्य नद्याम् इति वर्तते। इदानीं सः सम्राट् कस्य वा हेतोः सः सम्राट् कस्य वा हेतोः इति शौनकप्रश्नं परिहरति। शौनकः पृष्टवान् सूतपुराणिकं प्रति पूर्वमेव, कुतः अयं परीक्षित् राजा परीक्षित् कुतः भागवतं श्रुतवान् राज्यं परित्यक्तवान् इति पूर्वं प्रश्नं कृतवान्। इदानीं तस्य उत्तरम् इदानीम् अस्मिन् श्लोके तस्य उत्तरं दीयते। अतः अथो इत्यर्थः। अत्र अथो इति वर्तते, पश्यतु। अथ इत्यस्य अनन्तरं किम्? अनन्तरम् इत्यर्थः। अथो इत्यस्य अर्थः कः? अनन्तरम् इत्यर्थः। अथो इत्यपि अव्ययम्, अथ इत्यपि अव्ययम्, अनन्तरम् इत्येव अर्थः। अथो विहाय इमम्, अथो ब्रह्मशाप आकर्णन अनन्तरमेव पुरस्तात्, अर्थात् प्रथमं किं कृतवान्? पुरस्तात् प्रथमं तौ इहलोकपरलोकौ हेयतया विमृश्य, तौ तदेव उच्यते, तौ हेयतया विमृश्य। तौ नाम अयं लोकः स्वर्गलोकः, उभौ अपि लोकौ हेयतया विमृश्य हेयौ इति विमृश्य इमम् अमुञ्च लोकं विहाय, अतः अमुं लोकं विहाय एतल्लोकं विहाय, तत्र अर्थात् विहाय इत्यस्य कथम्? अत्रैव वर्तते किल, इमं लोकं विहाय इति कथम्? अस्मिन्नेव लोके भूलोके एव वर्तते, इमं लोकं विहाय इति कथम्? अतः इमं लोकं विहाय इत्यस्य अस्मिन् लोके निर्वेदं प्राप्य इत्यर्थः, वैराग्यम् अवाप्य। एतस्मिन् लोके वैराग्यम् अवाप्य कृष्णाङ्घ्रिसेवाम् एव अभिमन्यमानः, कृष्णस्य अङ्घ्रिसेवाम् अहं करोमि इत्येव अभिमन्यमानः, अर्थात् श्रेयस्साधनतया एतदेव समीचीनं भवति इति सम्यक् जानन् अमर्त्यनद्याम्, अमर्त्यनद्याम् इत्यस्य देवनद्याम्, अमरनद्यां, गंगानद्यां प्रायं यावज्जीवं, प्रायम् इत्यस्य एवमर्थः, प्रायं नाम यावज्जीवम् अनशनव्रतं संकल्प्य, तदेव उच्यते, प्रायम् अनशनव्रतं संकल्प्य उपाविशत्, प्रायं यावज्जीवम् अहम् अनशनं यथा स्यात् तथा उपाविशत् इत्यर्थः। सः अनशनव्रतम् उपाविशत् नाम स्वीचकार इत्यर्थः।
ತಕ್ಷಣಮೇವ ಸಹ ಸಚಿಂತಯನ್ನಿತ್ತಮತಃ ಶೃಣೋದ್ಯತ ಮುನೇಃ ಸುತೋಕ್ತಾನ್ನಿಕೃತಿಂ ತಕ್ಷಕಾಖ್ಯಾತ್ ಸ ಸಾಧುಮೇನೇನ ಚರೇಣ ತಕ್ಷಕಾದಲಂ ಪ್ರಸಕ್ತಸ್ಯ ವಿರಕ್ತಿ ಕಾರಣಂ ಅಥೋ ವಿಹಾಯ ಇಮಂ ಅಮುಂಚ ಲೋಕಂ ವಿಮೃಶ್ಯ ತೌ ಹೇಯತಯ ಅರ್ಥಾತ್ ಅಥೋ ಅನಂತರಂ ಸಹ ಕಿಂ ಕೃತವಾನ್ ಸಹ ಸಮ್ರಾಟ್ ಕಸ್ಯ ವಾ ಹೇತೋಃ इति पूर्वं शौनकः पृष्टवान् आसीत् तस्य इदानीम् उत्तरं प्रश्नं परिहरति अतो इति अथो ब्रह्मशापाकर्णसमनन्तरमेव मम अयं शापोऽपि विरक्तिहेतुत्वात् साधुः मम वैराग्यकारणम् अभूत् किं शापम् अतः इति अतः एतत् साधुः इति मन्वानः पुरस्तात् प्रथमं किं कृतवान् तौ इहलोकपरलोकौ अनित्यत्व दुःख मिश्रत्वात् अनित्यत्वं इहलोकस्य स्वर्गलोकस्य अनित्यत्वं मन्यमानः सः हेयतया विमृश्य अधिराट श्रीयुतम् इमं भूलोकं यथा तथा अमुं स्वर्गलोकञ्च निर्विद्य इत्यर्थः अर्थात् स्वर्गलोके अस्मिन् भूलोके स्वर्गलोके च वैराग्यम् अवाप्य निर्विद्य विहाय अस्मिन् संसारे मया श्रीकृष्णाङ्घ्रि सेवैव अत्यंत दुःख निवृत्ति सुखसाधनत्वात् कर्तव्या इति आलोचितवान् इति विमृश्य ज्ञातं वा किम् आलोचितं किं विमृष्टवान् किं विमृष्टवान् नाम अयं स्वर्गलोकोऽपि हेयः कुतः अनित्यत्वात् अयं भूलोकोऽपि हेयः अनित्यत्वात् दुःख आवृतत्वात् इति आलोच्य उभयत्रापि निर्वेदम् अवाप्य अनन्तरं किं कृतवान् भगवतः श्रीकृष्णस्य अङ्घ्रिसेवा एव अस्माकं यदिष्टं वर्तते मोक्षाख्यं पुरुषार्थः तादृशपुरुषार्थं प्रददाति इति विचिन्तयन् सः अतः तत्पादसेवा एव मया करणीया तत्कथा मया श्रवणीया इति कर्तव्या इति च विमृश्य तामेव म्रियमाणस्य आत्मनः कर्तव्याम् अभिमन्यमानः परीक्षते अमर्त्यनद्यां सर्वं विसृज्य राज्यादिकं सर्वं विसृज्य साक्षात् हरिद्वारं प्रति गतवान् तत्र अमर्त्यनद्यां गंगायां प्रायम् उपाविशत् प्रायोपवेशः इति उच्यते अतः प्रायम् उपाविशत् प्रायोपवेशः प्राय प्लस उपवेश उपाविशत् प्रायोपवेशः इत्यस्य अर्थः कः यावज्जीवम् आहारादित्यागः अर्थात् यावज्जीवम् उपवासव्रतस्य स्वीकरणम् तत्क्षणमेव सः इतः परं किमपि अहं न भक्षये जलमपि अहं न पिबामि इति प्रायोपवेशं नाम यावज्जीवम् उपवासव्रतं निरशनव्रतं सः स्वीकृतवान् इत्यर्थः अनशनव्रतं निरशनव्रतं स्वीचकार इत्यर्थः या वै लसत् श्रीतुलसी विमिश्र कृष्णाङ्गरेण्वभ्यधिकाम्बु नेत्री पुनात्यशेषानुभयत्र लोकान् कस्तां न सेवेत मरिष्यमाणः
तदेव उच्यते इदानीं। या वै लसक्षी तुलसी विमिश्र कृष्णाङ्गिरेण्वभ्यधिकाम्बुनेत्री पुनाति अशेषानुभयत्र लोकान् कस्तां न सेवेत मरिष्यमाणः। इदानीम् एवम् उच्यते। गङ्गानद्याम् अर्थात् गङ्गा समीपे गङ्गातीरे सः प्रायोपवेशे कारणं किम्? स्वकीयराज्ये स्वभवने एव प्रायोपवेशं स्वीकृत्य तत्रैव सर्वानपि ऋषीन् आहूय तत्रैव सः भगवद्ध्याननिरतः भवेत्। परन्तु तद्विहाय सः किं कृतवान्? राज्यादिकं सर्वं त्यक्त्वा परित्यज्य स्वसुतोपरि निक्षिप्य गङ्गां प्रति आगतवान्। कुतः? किं निमित्तम् इति चेत् इदुच्यते। या वै लसक्षी तुलसी विमिश्र कृष्णाङ्गिरेण्वभ्यधिकाम्बुनेत्री लसन्ती श्रीः यस्याः सा लसक्षीः। लसक्षीः लसक्षीः शोभायमाना कान्तिः। लसत् शोभायमाना श्रीः कान्तिः सा च तुलसी च लसक्षी तुलसी अर्थात् अत्यन्तं शोभायमाना या तुलसी वर्तते तया तुलसी विमिश्राः तुलसी विमिश्राः श्रीकृष्णाङ्गिरेणवः। ज्ञातं वा? श्रीकृष्णाङ्गिरेणुषु तुलसीदलानि भवन्ति। भक्ताः श्रीकृष्णस्य समीपम् आगत्य तुलसीदलं स्वीकृत्य श्रीकृष्णस्य पादार्चनं कुर्वन्ति। अतः लसक्षी तुलसी विमिश्र कृष्णाङ्गिरेणवः। अतः लसन्ती या श्रीः सा च सा तुलसी च लसक्षी तुलसी तया विमिश्राः रेणुः रेणो रेणवः। काः रेणवः? कस्य रेणवः? अङ्घ्रिरेणवः। कस्य अङ्घ्रिरेणवः? कृष्णस्य अङ्घ्रिरेणवः। एवञ्च कृष्णाङ्घ्रिरेणवः लसक्षी तुलसी विमिश्राः सन्ति। अतः लसक्षी तुलसी विमिश्र कृष्णाङ्घ्रि रेणवः तैः अभ्यधिकाम्बुनेत्री तैः अभ्यधिकं सर्वोत्कृष्टम् अम्बूदकम् अम्बु इत्यस्य अम्बूनि अम्बु नाम उदकं जलं तस्य नेत्री सर्वोत्कृष्टम् अम्बूदकम् अम्बु नाम उदकं तस्य नेत्री तद्वाहिनी। नेत्री इत्युक्ते नि धातोः नेता इति वर्तते। नेता पुंलिङ्गि नेत्री त्रिच् प्लस् स्त्री प्रत्यय स्त्री प्रत्ययः नेत्री इति भवति। नेत्री त्रिच् तृण भवति। नेता नेत्री इति भवति स्त्रीलिङ्गे। अतः नेत्री का? तद्वाहिनी का गंगा इत्यर्थः। उभयत्र उभयतीरस्थान् लोकान् जनान् पुनाति अशेषानुभयम् उभयत्र लोकान् अशेषान् लोकान् उभयत्र पुनाति का गंगा। उभयत्र उभयतीरस्थान् लोकान् उभयतीरेषु विद्यमानान् लोकान् इत्यस्य जनान् इत्यर्थः। जनान् पुनाति का पुनाति? सा पुनाति। सा का? अम्बुनेत्री। अम्बुनेत्री का?
गंगा एवञ्च या लसश्री तुलसी विमिश्र कृष्णांग्रिरेण्यभ्यधिकाम्बुनेत्री एकमेव पदं तत् उग्रं। कथं विग्रहवाक्यं लसश्रीः लसन्ती लसन्ती श्रीः यस्याः सा लसश्रीः लसत्क्षी च सा तुलसी च लसत्क्षी तुलसी लसत्क्षी तुलस्या तुलस्या विमिश्राः लसत्क्षी तुलसी विमिश्राः विमिश्राश्चताः कृष्णांग्रिरेणवश्च लसत्क्षी तुलसी विमिश्र कृष्णांग्रिरेणवः कृष्णस्य अंग्रिः अंग्री कृष्णस्य अंग्री कृष्णांग्री कृष्णांग्र्योः रेणवः कृष्णांग्रिरेणवः विमिश्राश्चताः कृष्णांग्रिरेणवश्च लसक्षी तुलसी विमिश्र कृष्णांग्रिरेणवः रेणुभिः रेणवः तैः रेणुभिः अभ्यधिकं रेण्यभ्यधिकम् अभ्यधिकं च तद् अम्बु च अभ्यधिकाम्बु अभ्यधिकाम्बु उदकं तस्य नेत्री लसक्षी तुलसी विमिश्र श्रीकृष्णांग्रिरेण्यभ्यधिक अभ्यधिकाम्बु नेत्री इति भवति ज्ञातं वा चारुतमम्। एवं या वै लसक्षी तुलसी विमिश्र कृष्णांग्रिरेण्यभ्यधिकाम्बुनेत्री पुनाति गंगा पुनाति कान् पुनाति उभयत्र लोकान् पुनाति अतः अशेषान् लोकान् उभयत्र पुनाति उभयत्र इत्यस्य उभयतीरस्थितान् सा पुनाति अतः मरिष्यमाणः पुरुषः मरणसमीपवर्ती पुरुषः कः तां न सेवेत कः पुरुषः तां गंगां न सेवेत अतः मम समीपे एव गंगा वर्तते अतः अहं गंगां समाश्रये इति सः उक्तवान् अत्र किञ्चित् स्वारस्यं वर्तते किं स्वारस्यम् एतावत् कुतः उक्तम् अत्र एतत् सर्वं कुतः उक्तं लसक्षी तुलसी विमिश्र कृष्णांग्रि रेणु इति वर्तते रेण्वद् अभ्यधिकाम्बुनेत्री इति उक्तं रेणुभ्यः सकाशात् इयं गंगा अत्यन्तम् उत्कृष्टा इति उक्तं ज्ञातं वा अत्र कीदृश्यः रेणवः तुलसी विमिश्रिताः रेणवः श्रीकृष्णपादाङ्ग्रि कृष्णाङ्ग्रि रेणवः कीदृश्यः रेणवः तुलसी विमिश्रिताः रेणवः ज्ञातं वा गङ्गायाः रेणुभ्यः अत्यधिकत्वं वर्तते आधिक्यम् अत्र उक्तं कुतः इति चेत् यं गङ्गा साक्षात् श्रीकृष्णस्य पादं प्रक्षाल्य समुद्गता वर्तते अतः रेणुः पुनः किञ्चिदिव श्रीकृष्णस्य पादं संस्पृश्य रेणुः निर्गतः परन्तु इयं गङ्गा पुनः तत्रापि ब्रह्मदेवेन पादप्रक्षालनानन्तरं यज्जलं निःसृतं तज्जलमेव इयं गंगा वर्तते एवञ्च ब्रह्मणः हस्तस्पर्शः वर्तते गंगायाः साक्षात् श्रीकृष्णस्य पादस्पर्शः वर्तते पादप्रक्षालितजलम् अतः लसक्षी तुलसी विमिश्र कृष्णांग्रिरेण्यभ्यधिकाम्बुनेत्री इति रेणुभ्यः आधिक्यं गंगायाः अत्र उक्तम् इति समीचीनम्
आचार्य मरिष्यमाणः इत्युक्ते मरिष्यमाण तत्र मरिष्य लृत् प्लस् शनच् एवम् एवं लृत् शानच् मरिष्यते मरिष्ये मरिष्यते म्री इति धातु म्री मरिष्यते धातु इति मृतिं गच्छति म्रियते म्रियते मरिष्यते मरिष्यते मरिष्यमाणः म्रियमाणः मरिष्यमाणः इदानीं म्रियमाणः मरिष्यमाणः कर्मणि तत्र कर्मणि म्रियमाणः कर्मणि प्लस् किञ्चित् मरिष्यमाणः इति उक्तम् उत्तरोत्तर इदानीं नैव मरणं गच्छति किल इदानीं म्रियमाणः सन् इति वक्तव्यं भवति वर्तमानकाले चेत् अतः मरिष्यमाणः इति उक्तम् उत्तरत्र सप्ताह अनन्तरं मरणं प्राप्नोति अतः मरिष्यमाणः अर्थात् मरणसन्निहितकालवान् यः सः गङ्गां किं न सेवेत तां कः न सेवेत उभयस्तान् लोकान् या पुनाति तां गङ्गां मरिष्यमाणपुरुषः किं न सेवेत इति उच्यते अनन्तरम् अत्र अत्र एवं वर्तते पश्यतु एतत् सर्वं इदानीं तुलस्याः प्रस्तावः कुतः एवं किल अतः उच्यते श्रीतुलसी इति उक्तं किल इदानीं ब्रह्मज्ञानसदृशी भवति इयं तुलसी इदानीं ब्रह्मज्ञानं सम्पादयितुम् अयं परीक्षित् प्रवृत्तिं करोति प्रवर्तते किल इदानीम् अतः ब्रह्मज्ञानसदृशत्वं वक्तुं तुलसी इति उक्तं तुलां सिनोति इति तुलसी ब्रह्मज्ञानेन तुलां सिनोति इति तुलसी अर्थात् सादृश्यं प्राप्नोति इत्यर्थः सिनोति इत्यस्य सिनोति इति तुलसी अथवा अन्यपत्रेभ्यः इयं तुलसी अत्यन्तं श्रेष्ठा तुलां स्यति खण्डयति इति तुलसी मम समाना अन्या काचित् वल्ली नास्ति इति तुलां स्यति खण्डयति इति तुलसी इति भवति तुलां स्थिनोति इति तुलसी अतः अर्थः ब्रह्मज्ञानसदृशी वर्तते ब्रह्मज्ञानस्य संसारनिवर्तकत्वं यन्माहात्म्यं तत् अस्याः तुलस्याः अपि अस्ति इति किञ्चिदिव तत्सादृश्यं वर्तते तनोति करोति मोक्षादिपुरुषार्थम् इति तुः विष्णुः अन्यत् अत्र अत्यन्तं स्वारस्यं तुलसी इत्यस्य अर्थः तुः किं तुलसी इत्यत्र तुः इत्यस्य अर्थः कः तु इति तनोति तनोति इति तुः तनोति करोति मोक्षादिपुरुषार्थं प्रददाति कः तनोति विस्तारयति कः भगवान् विष्णुः अतः तनोति इति तुः कः विष्णुः ज्ञातं वा तनोति इति तुः किं तनोति मोक्षं तनोति कः विष्णुः अतः तनोति इति तुः कः विष्णुः एवञ्च विष्णुसमीपे सर्वदा लसति इति तुलसी तदेव विग्रहवाक्यं कथं तुः तनोति इति तुः
तौ तौ लसति इति तुलसी तौ इत्यस्य सप्तमी विभक्तिः शम्भौ इति भवति किल तद्वदेव तौ देन्वौ देन्वाम् इति भवति अतः तौ तौ लसति इति तुलसी तस्याः मञ्जरी तस्या मञ्जरीभिः रजोभिः विमिश्राः कृष्णस्य अङ्घ्रिरेणवः तैः महादिकानि यानि अम्बूनि जलानि तेषां नेत्री लसक्षी तुलसी मंजीर रजो विमिश्र श्रीकृष्ण चरण रेणु समधिगत माहात्म्य अभ्यधिक सलिल प्रवाह आकुला इत्यर्थः एवञ्च याच अतः एव अशेषान् लोकान् उभयत्र पुनाति इत्यस्य कः अर्थः इत्यत्र उभयतीरस्थान् जनान् पुनाति इति एकः अर्थः अपरश्च उभयत्र इत्यत्र अन्तर्बहिश्च अस्माकम् अन्तः बहिश्च पुनाति अथवा एवं गङ्गायाः एतत् सामर्थ्यं वर्तते अन्येषां जलानां किं वर्तते सामर्थ्यं बहिः शुद्धिं करोति गङ्गा पुनः अन्तःशुद्धिं प्रददाति अतः उभयत्र इत्यस्य अन्तर्बहिश्च पुनाति उभयत्र इत्यस्य इहलोके अनन्तरं परलोके च शुद्धिं परलोके नरकपातादि निवर्तनलक्षणां शुद्धिं करोति नरकं प्रति न गच्छति यः कोऽपि यः एकदा गङ्गानद्यां स्नानं करोति सः कदापि नरककवाटोद्घाटनं न कुरुते अतः मरिष्यमाणः पुमान् कस्तां गङ्गां न सेवेत कथं न सेवेत अवश्यं सेवेत अतः त्रिविक्रमा विचिन्तय बहुधा एकवारं गङ्गां प्रति स्नानं करोतु पद्मावती प्रतिदिनं करोति इदानीम् अत एव मया उच्यते पद्मावती धन्या अरे अतः मया उच्यते हरये नमः इति हरये नमः हरये नमः अलेक्साण्डर् कुत्र वर्तते तुलसी कुत्र वर्तते इदानीं तुलसी रष्या देशे वर्तते समीचीनं प्रत्येकं स्वदेशे नामकीर्ति कुत्र वर्तते रष्या देशे पद्मावती अहं भारतदेशे अस्मि पुण्यवती गौरधाम्नि पुण्यवती यतः तत्र गङ्गानद्यां स्नाति सा स्नानं न करोमि इदानीम् अत्यन्तं शैत्यं वा शैत्यमस्ति अत्यन्तं शैत्यं वर्तते केचन स्नानं कुर्वन्ति किन्तु अहं न शक्नोमि ओके हरये नमः श्रीकृष्ण हरे हरये नमः